नमो नमः। समयः सञ्जातः, अतः आम् आम् वयं आम् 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 प्रारम्भं कर्तुं शक्नुमः। वस्तुतः अस्माकम् आम् अध्यक्षवैराः अपि समागताः, मुख्यातिथिवैराः अपि अत्र समासीनाः सन्ति। अतः समागताः प्रारम्भं सन्ति। आमामाम्। पुनश्च सम्प्रति भवन्तः जानन्ति एव अस्माकम् अद्य विशेषरूपेण सम्भाषणवर्गस्य उद्घाटनमहोत्सवः वर्तते। अतः सर्वादौ अहम् असमप्रान्ततः अस्मि डाक्टर् सागरिका भट्टाचार्य भवतां सर्वेषां समक्षं सञ्चालिकारूपेण एव समासीना अस्मि। इदानीम् अहं लोकभाषा प्रचारसमितिपक्षतः प्रत्येकस्मिन् मासे अस्माकं 20 दिवसीय सम्भाषणवर्गः यः आयोज्यते तस्य एव नूतनतया पुनरपि जनवरी मासस्य अस्मात् दिनाङ्कात् एव प्रारभ्यते पुनरपि एकः वर्गः। अस्मिन् वर्गे अद्य भवतां सर्वेषाम् अहं स्वागतं करोमि। सर्वादौ अहम् अत्र ये खलु अध्यक्षवैराः सन्ति डाक्टर् विपिनबिहारी शतपथी महाभागाः तेषामपि अहं स्वागतं करोमि। अनन्तरं मुख्यातिथिरूपेण ये खलु समासीनाः याः मान्याः समासीनाः सन्ति डाक्टर् एस् सुमति महाभागाः महाभागानां कृतेपि नमनं करोमि, स्वागतं च विदधामि। औपचारिकरूपेण अहं स्वागतं सर्वेषां करोमि। इदानीं सर्वादौ अस्ति वेदपाठः इति पैरायः या वर्तते अस्माकं मूलभूता एव। अतः वेदपाठेन अद्यतनीय उद्घाटनमहोत्सवस्य प्रारम्भं कर्तुम् अहम् अस्मत्सु विराजमानाः कटकमण्डलशाखायाः अध्यक्षवैराः डाक्टर् अरुणरञ्जनत्रिपाठी महाभागाः सन्ति। महाभागानां कृते अहं सविनयम् अनुरोधं करोमि। ॐ नमो नमः। सर्वेभ्यो नमो नमः। जय जगन्नाथ। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुभागुंसस्तनुभिर्व्यसेमहि देवहितं यदायुः सतमिन्नो शरदो अन्ति देवा यत्रा न सकराजरसं तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानुमध्या रिरिसतायुर्गन्तो अदितिर्द्यौरदिति रन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदिति पञ्चजना अदितिर्जातमदितिर्जनितम् ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। जयतु संस्कृतं जयतु भारतम्। भूरिशो धन्यवादाः मान्याः। सम्प्रतिरस्ति स्वागतभाषणमिति पैरायः। वस्तुतः वयं जानीमः अस्माकं विधि एव वर्तते, परम्परा एव एषा वर्तते यत् वयम् अतिथीनां स्वागतं सदैव कुर्मः। अतिथिदेवो भव इति उच्यते। अतः स्वागतपैरायं साधयितुम् अस्माकं मध्ये विराजमानाः सन्ति पश्चिममेदिनीपुरस्थ भट्टमहाविद्यालयस्य अध्यापकः मान्याः डाक्टर् सनातनदास महाभागाः। अहं महाभागानां कृते अनुरोधं करोमि यत् स्वागतभाषणमिति पैरायं कृपया साधयन्तु इति। ॐ नमो नमः। ॐ आङ्गिकं भुवनं यस्य वाचिकं सर्ववाङ्मयं
आहार्यं चन्द्रतारादि तं नुमः सात्विकं शिवं नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। अद्य जानुवारी मासस्य दशमदिनाङ्के लोकभाषाप्रचारसमित्या आयोजितस्य विंशतिदिवसात्मकस्य संस्कृतसम्भाषणवर्गस्य उद्घाटनमहोत्सवः शुभारम्भश्च। महोत्सवेऽस्मिन् समागतेभ्यो समुपस्थितेभ्यो सर्वेभ्यो अतिथिभ्यो लोकभाषाप्रचारसमितेः सदस्येभ्यो सम्मानीयेभ्यो पूजास्थानेभ्यो च नमो नमः। अत्र समुपस्थितानां समेषां गुरुजनानां छात्राणां अध्यापकानां अध्यापिकानां सुहृदां च सुस्वागतम्। समारोहस्यास्य सम्भाषणवर्गस्यास्य च ये खलु प्राणभूताः जिज्ञासवः ज्ञानपिपासवः सम्भाषणवर्गस्य अन्तेवासिनः छात्राः संस्कृतभाषां ज्ञातुं नितरां समुत्सुकाः तेभ्यो विद्यार्थिभ्यो ताभ्यो विद्यार्थिनीभ्यश्च स्वागतं नमस्काराः धन्यवादाश्च विज्ञाप्यन्ते। अद्य समुनुष्ठितस्य अस्य कार्यक्रमस्य अध्यक्षपदवीम् अलङ्कुर्वन्ते सम्मानीयाः डॉक्टर विपिन बिहारी शतपथी महाभागाः। महोदयेभ्यो नमो नमः। एतेभ्यो महोदयेभ्यो स्वागतं सुस्वागतं। कृपया अत्र अनुष्ठानस्य अध्यक्षपदवीम् अलङ्कुर्वन्तु इति। अनुष्ठानस्य अस्य मुख्य अतिथिपदम् अलङ्कुर्वन्ति सम्माननीयाः पूज्याः सुरभारती समुपासकाः विदुषिण्यः अध्यापिकाः डॉक्टर एस सुमति महोदयाः। एताः खलु महोदयाः तिरुचिरापल्लीस्थिते BH महाविद्यालये अध्यापिकारूपेण स्वकार्यं निर्वहन्त्यः सन्ति। एतासां महोदयानां स्वागतं सुस्वागतं। महोदयाः कृपया अद्य अनुष्ठानस्यास्य मुख्यातिथिपदम् अलङ्कुर्वन्तु इति अनुरुन्धे। पुनः स्वागतं करोमि सम्भाषणवर्गस्य शिक्षिकान् सम्माननीयान् डॉक्टर सागरिका भट्टाचार्य महोदयान्। एताः खलु महोदयाः लोकभाषाप्रचारसमितेः राष्ट्रियसम्भाषणसचिवाः। अद्य पुनः प्रारभ्यमानस्य सम्भाषणवर्गस्य उद्घाटनानुष्ठानस्य च सञ्चालकाः अपि वर्तन्ते एताः महोदयाः। महोदयाभ्यो प्रणामाः स्वागतं च व्याह्रियन्ते। पुनः स्वागतं करोमि लोकभाषाप्रचारसमितेः कटकमण्डलशाखायाः अध्यक्षपादान् सम्माननीयान् डॉक्टर अरुणरञ्जन त्रिपाठी महोदयान्। महोदयाः वेदपाठमाध्यमेन वैदिकमन्त्रोच्चारणेन अस्मान् सदा स्नापयन्तु इति। सम्माननीयाः सुरभारती समुपासकाः विदुषिण्यः स्वागतगीतगायिकाः श्रीमती मोनालिसा पाणी महाभागाः अपि अत्र निबन्धे स्मरणीयाः। तान् पुनः स्वागतं सुस्वागतम्। पुनः स्वागतं करोमि लोकभाषाप्रचारसमितेः मूलभूतान् प्राणभूतान् गुरुवर्यान् पूजनीयान् अध्यक्षपादान् डॉक्टर सदानंद दीक्षित महाभागान्। पुनः अहं स्वागतं करोमि सम्माननीयान् सदा कार्येषु निरतान् कृतभूरि परिश्रमान् लोकप्रियान् विभूतिनारायण कर महोदयान्। प्रसंगेऽस्मिन् समुपस्थितान् पूजनीयान् अध्यक्षान् अध्यापकान्
लक्ष्मीकान्त षडङ्गी महोदयानपि हृदयेन स्मरामि। ते खलु अत्र स्वागतार्हा प्रमाणाश्च। सर्वेभ्यो नमो नमः। संस्कृतं लोकभाषा भवतु लौकिकभाषा भवतु प्राकृतजनानामपि भाषा भवतु, जगतः सर्वे जनाः मानवाः अस्यां भाषायां वार्तालापं कुर्वन्तु। सर्वे खलु भारतीयानां संस्कृतिः जानीयुः। सा च संस्कृतिः सम्पूर्णतया संस्कृतनिष्ठा एव। तदर्थम् अस्माभिः न केवलं वेदोपनिषद रामायण पुराणादीनाम् अध्ययनं कर्तव्यम्, अपि च तन्निबद्धा तन्निष्ठा भाषा सुतरां विज्ञेया। सा खलु भाषा संस्कृतम् एव। सुरवाणी देववाणी वा इत्यपि उच्यते लोके। अस्यां भाषायां निहिता जागरूकशक्तिः अपरासु भाषासु प्रायः न उपलभ्यते। अत्र समाजमङ्गलमूलकाः उपदेशाः यथा प्राप्यन्ते तथैव आयुर्वेद भूविज्ञान शल्यचिकित्सा वैमानिकविद्यादयः सर्वे आधुनिकविज्ञानविषयाः अपि विराजन्ते अत्र। लोकानां चरित्रं विनिर्मितं भवति अस्याः भाषायाः सम्यक् ज्ञानेन। तदर्थम् अस्माभिः प्रयत्नः विधेयः। लोकभाषा प्रचार समितिः एतदेव कार्यं बहुभ्य वर्षेभ्यो प्राक् आरब्धम्। लोकभाषा हि संस्कृतम् इति अस्याः समितेः ध्येयवचनम् एव। अस्माभिः इतोपि समितेः कार्येषु आत्मनियोजनं कर्तव्यम्। सततं संस्कृतमातुः सेवा करणीया। अनेन देशस्य मङ्गलं स्यात्, जगतः मङ्गलं च स्यात्। अन्तिमे सर्वेभ्यो पुनः पुनः स्वागतं करोमि। मनुवचनस्मरणेन वाचं मे इव विरम्यते। एतद्देशप्रसूतस्य स्वकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। जयतु संस्कृतं, जयतु भारतम्। नमो नमो महोदया। गुरुषु धन्यवादाः मान्याः। अत्यन्त सुष्ठुतया सरलतया वाक्पटुयतया एव भवद्भिः उपस्थापितं स्वागतभाषणम्। अतः स्वागतपैरायेऽस्मिन् अहं भवतां कृतेऽपि हार्दिकं स्वागतं वितनोमि। नमो नमः, धन्यवादाः। सम्प्रतिरस्ति स्वागतगीतम् इति पैरायः। अस्मिन् पैराये अस्माभिः सह संलग्नाः सन्ति। अत्र कार्यक्रमे उपस्थिताः सन्ति मान्याः श्रीमती मोनालिसा पाणी महाभागाः। अतः अहं महाभागानां कृते सविनयम् अनुरोधं करोमि यत् कृपया स्ववाण्या सुललितकण्ठेन अस्मान् स्वागतगीतं श्रावयन्तु इति। ओम नमो नमः। सर्वेभ्यो नमो नमः। तेरा कब आएगा? मेरा थोड़ा टीचर लोग बोल रहे हो, हम लोग का सुनिए तो। ये भी टीचर है क्या? कृपया अन्ये म्यूट कुर्वन्तु। सर्वेभ्यो नमो नमः। वन्दे भारतवर्षं, वन्दे भारतवर्षं, वितरति जनमानसमोहन, वितरति जनमानसमोहन। विरतवाञ्छितहर्षं, वन्दे भारतवर्षं, वन्दे भारतवर्षं। पुण्यमहोदधि पूजितपादं विश्वविधोषित गौरववादं। पुण्यमहोदधि
पूजितपादं विश्वविधोषित गौरवपादं कविकुलवन्दित हिमगिरिमण्डित कविकुलवन्दित हिमगिरिमण्डित देवनिसेवितदेशं वन्दे भारतवर्षं वन्दे भारतवर्षं मणिमयभूधर शोभिशरीरं दीर्घमनोहर सागरतीरं मणिमयभूधर शोभिशरीरं दीर्घमनोहर सागरतीरं हृदनदसङ्कुल काननमञ्जुल हृदनदसङ्कुल काननमञ्जुल चन्दनचर्चितवेषं वन्दे भारतवर्षं वन्दे भारतवर्षं कण्ठविभूषण निर्झरहारं संस्कृति दीप्तमुदारं कण्ठविभूषण निर्झरहारं संस्कृति दीप्तमुदारम् अलिकुलगुञ्जन विहगमधुस्वन अलिकुलगुञ्जन विहगमधुस्वन मञ्जुमधुरपरिवेशं वन्दे भारतवर्षं वन्दे भारतवर्षं वितरति जनमानसमोहन वितरति जनमानसमोहन मविरतवाञ्छितहर्षं वन्दे भारतवर्षं वन्दे भारतवर्षं वन्दे भारतवर्षं धन्यवादः धन्यवादाः मन्नाः। अत्यन्त सुललितकण्ठेन सस्वरेण एव गीतगानं सम्पाद्य स्वागतपैरायस्य अत्र सुष्ठु उपस्थापनं जातम्। अतः अहं महाभागानां कृते अत्यन्तं हृदयपूर्वकं धन्यवादं वितनोमि। सम्प्रतिरस्ति गर्भपैरायः। वस्तुतः अयं पैरायः मुख्यातिथीनां पैरायः वर्तते। मुख्यातिथेः श्रीवचनैः वयं मुग्धाः, वयं प्रसन्नाः, वयं प्रेरिताः भवामः। तदर्थम् अहं सर्वादौ मत्पक्षतः स्वागतं विदधामि। ततः परम् अहं सविनयं सश्रद्धम् अनुरोधं करोमि अस्मत्सु अद्यतनीयकार्यक्रमस्य मुख्यातिथिवैराः याः वर्तन्ते डॉक्टर एस् सुमति महाभागाः। महाभागानां कृते अहं सविनयम् अनुरोधं करोमि यत् कृपया स्व आशीर्वचनैः अस्मान् उपकुर्वन्तु, प्रेरयन्तु च। ओम नमो नमः। नमो नमः। नमो नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरते कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सर्वेषां कृते स्वागतं। मम नाम सुमति। अहं तमिळ्नाडु मध्ये तिरुचिनगरे वसामि।
सर्वप्रथम चरो सदानंद महोदय तथा कुशल महोदय को प्रणाम तथा धन्यवाद है। इति उद्घाटन अध्यक्ष डॉक्टर विपिन बिहारी सत्पथी महोदय, संचालिका डॉक्टर सागरिका महोदय, डॉक्टर सनातन दास महोदय, डॉक्टर अरुण रंजन त्रिपाठी महोदय, श्रीमती मोनोलिशा महोदय, सर्वेभ्यः नमस्कारं, नमो नमः। अस्य महान् अवसरस्य कृते लोकभाषा प्रचार समिति परिवारस्य अपि धन्यवादः, अन्ततः नमो नमः। संस्कृतम् इति पदस्य अर्थः सम्यक् प्लस् कृतम्। सम्यक् इत्यर्थस्य सम्पूर्णतायः, कृतम् इति उपसर्गस्य संयोगात् निष्पन्नम्। एवं संचारस्य, पठनस्य, श्रवणस्य, भावस्य अतिक्रमणम् अभिव्यक्ति च कर्तुम् शब्दावल्यः प्रयोगस्य दृष्टावा च सम्पूर्णताय परिष्कृतं वा सम्पूर्णताय कृतम् इति सूचयति। संस्कृतभाषा विश्वस्य प्राचीन, उत्तम तथा श्रेष्ठतम भाषा इति कारणात् संस्कृतभाषा देवभाषा इति मन्यते। सर्वभाषाणां जननी संस्कृतभाषा। स अतीव सरल, सरसा, सुबोध च। संस्कृतभाषायां विपुलं साहित्यं वर्तते। शास्त्रीयाः ग्रन्थाः अपि तस्यां विद्यन्ते, यथा वेदाः, इतिहासः, श्रुति, स्मृति, उपनिषदं, रामायणं, महाभारतं, पुराणानि, अर्थशास्त्रं, मनुस्मृति आदिशास्त्राणि च। बहवः कवयः संस्कृतेनैका रचना अरचन्। संस्कृतभाषा भारतदेशस्य ऐक्यं साधयन्ति। सर्वेषु प्रदेशेषु जनः संस्कृतभाषा सम्मान्यते। अधुना एकं दिवसं वयं कम्प्यूटरे, सेल्फोने च उपयुज्यन्ते अस्मिन् संगणकभाषा अस्माकं संस्कृतभाषा आविष्कृतः। न केवलम् एतत्, कृषिः, ज्योतिषः, खगोलशास्त्रं, गणितं, भौगोलिकविज्ञानं, चिकित्साविज्ञानं सर्वम् अस्माकं संस्कृतभाषायां संक्षेपणव्याख्यातं कुर्वन्ति। ये संस्कृतं मुख्यविषयं च जानति स व्यक्तिः अतीव सफलतया तस्मिन् विषयक्षेत्रव्यक्तिः। उदाहरणतः महान् गणितज्ञ रामानुजः। सः सुप्रसिद्ध संस्कृतं गणितम् अपि जानाति। अतः स जगति अतीव सफलः गणितज्ञः अस्ति। अधुना दिवसे अस्मिन् भारतस्य स्थानेषु कश्चन ग्रामेषु जनः संस्कृत भाषयन्ति। मातूर तथा होसहल्ली कर्नाटक, जिरी बागरव मोहद मध्य प्रदेश, शशाना ओडिशा, गणोडा राजस्थान। वयं संस्कृत भाषां वधायः तथा अस्माकं शरीरम् अस्माकं फुफ्फुसेषु मीन्स द लंग्स व्योयं करोति। तस्मिन् समये अस्माकं फुफ्फुसाः, हृदयं च सुकार्यं भवति। एतत् वैज्ञानिकता सिद्धमस्ति। अत एव वयं संस्कृतं शिक्षामः, सुष्ठु वदामः, स्वस्थाः च तिष्ठामः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्। सुरभारती समुपस्थिताः इति मत्वा वयम् आशास्महे यत् अस्माकं मध्ये अद्यतनीय उद्घाटनसत्रस्य मुख्यातिथिवैराः भवेयुः। अस्माकं मध्ये आशीर्वचनं सञ्चरन्तु इति। तत् कार्यं सम्पद्यते महाभागैः।
अत्यंत सुष्ठुतया सौष्ठव वृद्धिर्हेतुः अस्मान् प्रेरयितुं च अद्य अस्माकं मध्ये एव अत्यंत दृढतया एव प्रतिपन्नं कृतवत्यः मान्याः महाभागाः। पुनश्च अहं हृदयतलतः हार्दिकं धन्यवादं वितनोमि। मान्याः एवं प्रकारेण अस्माभिः सह संलग्नाः भूत्वा सदैव अस्मान् प्रेरयन्तु इति मे वाञ्छा। अतः पुनरपि आयान्तु, पुनरपि आशीर्वचनैः उपकुर्वन्तु इति प्रकाम्य अत्र एव प्रणमाञ्जलिं साधयामि, निवेदयामि च। ओम नमो नमः। सम्प्रति अस्माकं मध्ये वयं जानीमः यावत् पर्यन्तम् एकस्य गृहस्य गृहस्थः यः भवति मुख्यरूपेण मूलरूपेण तेषाम् आशीर्वचनस्य प्रयोजनीयता भवति एव। अतः अद्य अपि उद्घाटनसत्रे मान्याः अस्माकं राष्ट्रीय अध्यक्षवैराः उत अस्माकम् आधारपुरुषवैराः समासीनाः सन्ति। अतः मम महती इच्छा जायते, अस्माकं सर्वेषां च वाञ्छा अपि वर्तते यत् कृपया स्व आशीर्वचनैः अस्मान् प्रेरयन्तु, उपकुर्वन्तु इति मान्याः डॉक्टर सदानंद दीक्षित महाभागाः। ओम नमो नमः। ओम असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ओम शांति शांति शांति। ओम लोकभाषा प्रचार समिते एषः कश्चन आनुपूर्विकः कार्यक्रमः प्रतिमासं सामान्य जनेषु संस्कृत संभाषणस्य अभ्यासार्थं प्रचाल्यते। अद्यापि अस्यैव कार्यक्रमस्य समुद्घाटनम् अस्माकं सर्वेषामपि श्रद्धेया डॉक्टर एस सुमति महोदयः स्वेन भाषणेन अतीव सुंदरतया सा बोधितवती, उद्घाटनं कृतवती। तदर्थम् अहं तस्या कृते हार्दिकं धन्यवादं कार्तज्ञं च विज्ञापयामि। द्वितीयतः ये अत्र छात्राः अत्यन्तम् उत्साहेन अस्मिन् कार्यक्रमे भागं नयन्ति। अहं तेभ्यः सर्वेभ्यः अत्र हार्दं स्वागतं करोमि, निवेदनं च करोमि यत् कार्यक्रमस्य पूर्णम् आनन्दं ते नयन्तु। अहं तु यदा संस्कृत संभाषण वर्ग प्रचलति सर्वदैव अनुभवामि यथा अहं संस्कृत गंगायाम् उपविश्य मंदाकिन्याः अपरं पारं गच्छामि इति, गच्छन् अस्मि इति। नाम गंगायां मम नौका प्रचलति, तत्र मंदं मंदं पवन वहति, तत्र वारिकणाः समागच्छन्ति, अत्यन्तम् आनन्दतुन्दिलं मनः भवति। तत्रैव शनैः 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 यथा गंगा नद्यां तरंगाः समागच्छन्ति तथैव संस्कृत तरंगाः तत्र समागच्छन्ति। शनैः शनैः वयं गंगायाः बारी सेकेन आनन्दिताः सन्तः संस्कृतस्य अमृतं मधुरं रसं पिबामः। तथैव अस्माकं गंगा तो नास्ति, अस्माकम् अत्र सागरिका अस्ति। या तत्र सागरिकायाः अन्तस्तु बहु दूरं नौकया गन्तुं न शक्यते, अस्माकम् अभ्यासो नास्ति। तथापि सागरिका बलात् अस्मान् नयति। सागर तीरे सागर बक्षसि
गंगातीरे यथा संस्कृत नौका प्रवहति तथा सागरिका अस्मान् बलान् नयति तत्र सागरस्य अन्तः आगच्छन्तु। अत्र रत्नानि सन्ति, अत्र बहवः अस्माकं जीवाः सन्ति, मत्स्याः सन्ति, पुनः अस्माकं शङ्खाः सन्ति, शङ्खो अस्ति, अन्य बहूनि वस्तूनि सन्ति। आगच्छन्तु आगच्छन्तु, अत्र रत्नानि, संस्कृत रत्नानि भवन्तः सागरवक्षतः सर्वे नयन्तु। तादृशं प्रयत्नं सा प्रतिमासं करोति, तस्या प्रयत्नः सफलोऽपि भवति। अनेके बालकाः, अनेकाः बालिकाः, अनेके वयस्काः जनाः अपि अत्र भागं नीत्वा अत्यन्तम् आनन्दम् अनुभवन्ति। अतः अहं पुनः पुनः तत्र तस्याः सागरिकायाः यथा वक्षस्थलं यथा सर्वेषां कृते तत्र उन्मुक्तम् अस्ति संस्कृत मातुः कृते, तथैव सा सागरिका सर्वेषां कृते संस्कृतामृतं पाययित्वा तत्र सर्वेषां धन्यवादार्हा भवति। अहमपि धन्यवादान् अत्र व्याहरामि। तृतीयतः डॉक्टर बिपिन सत्पथी महोदयास्तु अत्यन्तं निरन्तरतया अस्मिन् कार्यक्रमे ते नेतृत्वं नयन्ति, मार्गदर्शनं कुर्वन्ति, कार्यक्रमः प्रचलति। अद्य प्रातः अहं चिन्तितवान् तत्र ये भागं नयन्ति यथा मोनालिसाया एकः अपूर्वः गुणः, अपूर्वा प्रतिभा अस्ति। अत्यन्तं सुन्दरतया सावलीलतया मनोमुग्धकरतया सा गीतं प्रस्तौति। अतः विपिन महोदयं निवेदयामि, यदि मोनालिसायाः कानिचन गीतानि ध्वन्यङ्कितानि कर्तुं शक्यन्ते तर्हि तथा कृत्वा सर्वत्र तस्य प्रसारणं यथा भवेत् तदर्थं डॉक्टर बिपिन सत्पथी महोदय प्रयत्नं कुर्वन्तु। विपिन नारायण महोदयमपि अहं तथा निवेदयामि, बहु सुन्दरं भवेत्, अन्येपि ज्ञातुं शक्नुयुः। अतः तथा अस्ति। चतुर्थतः मम कथनमस्ति, विशेषतः अत्र भगिनी सुमति अस्ति, तामहम् उक्तवान् अद्य यत् भवन्तः सर्वेपि, न केवलं सुमति भगिनी अपि तु सावित्री अस्ति, अन्येपि सन्ति, अत्र कृष्ण मन अत्र सन्ति, लक्ष्मीकान्तोपि तस्यापि अनेके छात्राः स्युः। अधिकाधिकाः छात्राः अस्य लाभं नयेयुः। प्रायः पश्यामि 25-30 छात्राः भागं नयन्ति, किन्तु अद्य तु प्राय 40 अधिकाः छात्राः अत्र सन्ति, भागभागिनः सन्ति। अधिकाधिकाः छात्राः भागं नयन्तु, 50 वा 60 वा यदि भागं नयेयुः तर्हि बहु समीचीनं स्यात्। तदर्थं कश्चन प्रयत्नः करणीयः। विशेषतः सुमति भगिनी मया तदर्थं प्रार्थ्यते यत् सा एतदर्थं किञ्चित् प्रयत्नम् अधिकतया करोतु। यतोहि तमिळ्नाडु राज्ये संस्कृतस्य भूयसी प्रगतिः नास्ति, अतः तादृशं वातावरणं नास्ति। तथापि यदि केचन छात्राः, काश्चन छात्राः अत्र पठन्ति संस्कृतं, तेपि प्रथमतः संस्कृत सम्भाषणवर्गे भागं नयन्तु। अस्माकं तु अधिकं किमपि देयं नास्ति, केवलं 100 रूप्यकाणां वयं देयं नयामः, तत्तु तुच्छमेव, किमपि तथा नगण्यम् इति वक्तुं शक्यते। अतः तदर्थं कश्चन प्रयत्नः करणीयः। अहम् अधिकं न वदामि, केवलं कार्यक्रमस्य साफल्यं कामये। अहं तु अन्यस्मिन् कर्मणि व्यग्रः आसं, किन्तु तत्र शृणोमि, बहु सुन्दरतया, समीचीनतया, सावलीलतया, प्रोत्साहकतया, प्रेरकतया अस्माकं कार्यक्रमः प्रचलति। अतः पुनः पुनः सर्वेभ्यो धन्यवादान् विज्ञापयामि, निवेदयामि। अस्य कार्यक्रम साफल्यार्थम् अन्येपि प्रयत्नं कुर्वन्तु। यतोहि सर्वदैव संस्कृतनिमित्तं कश्चन प्रयत्नः आवश्यकः भवति। सहजतया लीलया अस्माकं संस्कृतकार्यं न भवति। अतः अस्माकं प्रयत्नः सर्वत्र आवश्यकः। पुनः प्रयत्नार्थमपि केचन नेतृत्वं नयेयुः। अधुना नेतारस्तु अनेके समागताः इति अधुना लोकभाषा प्रचार समिते स एव आनन्दस्य विषयः। कुशलसदृशाः, विभूतिनारायणसदृशाः, सागरिकासदृशाः अत्र राष्ट्रनेतारः समागताः सन्ति। अतः नेतृत्वस्य अधुना प्राय अभावः नास्ति, किन्तु नेतृत्वस्य तत्र दिग्दर्शनं मार्गदर्शनं कर्तुमपि अनेके समागताः, यथा अस्माकं डॉक्टर बिपिन सत्पथी महोदय भवन्तु, रीता तिवारी महाभागा भवतु, अथवा एम बी रमेश जोइस महाभागा भवन्तु, ये निरन्तरं कार्यक्रमेषु भागं नयन्ति। तथैव कार्यक्रमं सुन्दरं मनोमुग्धकरं कर्तुं मोनालिसा अस्ति, अन्या अपि काश्चन भगिन्यः भ्रातरः सन्ति, तेपि तथा कुर्वन्ति। अतः एकं सामग्रिकं सुन्दरं वयं
रूपं वयम् अत्र द्रष्टुं शक्नुमः। पुनः कुशलसदृशा द्वित्रा दश वा भवेयुः तर्हि समग्रं राष्ट्रं समग्रं विश्वमपि वयं जेतुं शक्नुमः। तथा नास्ति, वयम् अग्रे अग्रे गच्छामः। अस्तु, समीचीनं, धन्यवादः, नमो नमः। महाप्रभु जगन्नाथः सर्वेभ्यः शान्तिम्, आनन्दं, धैर्यं, साहसं, प्रेरणां, पुनः शक्तिं, साफल्यं च ददातु इति प्रार्थये। नमो नमः, नमो नमः, धन्यवादः। गुरुषु धन्यवादाः। गुरुपादाः अस्माकं जनकपादाः। वस्तुतः जनकस्य एव आशीर्वचनैः वयं सर्वेपि अग्रेसरामः। अस्माकं में जनक आशीर्वचनं में अत्यन्तम् आवश्यकं वर्तते। अद्यापि दिग्दर्शनं कृतं में दिग्दर्शनं जातं, पुनश्च मार्गदर्शनैः केचन बिन्दवः अत्र उपस्थापिताः, अत्र समुपस्थापिताः महाभागैः। तदर्थं वयं सर्वेपि उपकृताः, वयं सर्वेपि अग्रेसरान्विताः भवामः इति प्रकारेण महाभागानां कृते, जनकपादानां कृते, आधारपुरुषवैराणां कृते पुनरपि हार्दिकं धन्यवादं वितनोमि। इतः परम् अहम् अत्र पश्यामि, अस्माकं मध्ये आदर्शपूर्वकाः ये खलु महाभागाः समासनाः सन्ति, मान्याः एम.वी. रमेश जोइस महाभागाः। अतः महाभागानां वाक्चातुर्येन अपि वयम् उपकृताः भवामः, आशीर्वचनैः वयं सन्तुष्टाः भवामः इति प्रकारेण अहं स्वागतपूर्वकं सविनयम् अनुरोधं करोमि यत् 5 निमेषेषु किञ्चित् स्ववक्तव्यमत्र उपस्थाप्य अस्मान् उपकुर्वन्तु इति। ओम नमो नमः। सर्वेषां नमो नमः। अत्र ज्येष्ठाः अधिगत विद्याः जनाः अधिकाः सन्ति। अहं तु अधिकाधिकं न अधीतवान्, संस्कृत संभाषणमेव कृतवान्। भवतु नाम। या श्रद्धा धारणा मेधा वाग्देवी विधिवल्लभ भक्तजिह्वाग्रसदना शमादिगुणदायिनी सा मे वसतु जिह्वायां वीणा पुस्तकधारिणी मुरारिवल्लभा देवी सर्वशुक्ला सरस्वती। वयं जानीमः संस्कृत भाषा तो जगती तले अत्यन्तं सुष्ठुः कृतं भाषा, सम्यक् कृतं भाषा। अधिकाधिक पद संपत्तिः यदि यस्यां भाषायां यस्यां कस्यां भाषायाम् अस्ति इति वदामः चेत् सगर्वेण वक्तुं पारयामः संस्कृत भाषायाम् इति। इतोप्यतिशयं विषयम् एकमस्ति, प्रायः ये अधीत विद्याः ते जानन्ति। सान्दर्भिक अनुसारं सन्दर्भानुगुणं नूतन पदसृष्टिः अस्यां भाषायाम् उपलभ्यते। उदाहरणार्थं ये सम्भाषणशिबिरं चालयन्ति ते प्रायः एतत् जानन्ति। यदा अहम् एकवारं सदा सम्भाषणशिबिरं चालितवान्, एकः आगत्य पृष्टवान्, महोदय मिक्सर् कृते किं वदन्ति? तस्मिन्नेव क्षणे मया उक्तं मिश्रकम् इति। 5 निमेषानन्तरम् अन्यः एकः पृष्टवान्, ग्रैण्डर् कृते किं वदन्ति इति। चूर्णकम् इति उक्तवान्। अनन्तरं चिन्तितवान्, सर्वमपि एक एव मिशिन् तत् कार्यं सर्वं करोति। तस्य पदान्वेषणं पद नूतनपदानां तत्र उत्पादयितुं संस्कृतभाषायां तत्र शक्तिः अस्ति, अन्यासां भाषायां एतन्नास्ति इति अहं मन्ये, अथवा अहं चिन्तयामि, अथवा मम सीमित बुद्धेः तथा भाति। भवतु नाम। किन्तु अत्र ये संस्कृत संभाषण शिबिरं प्रवेष्टुम् इदानीम् उपविष्टाः, भवतां कृते एकमेव वाक्यं वक्तुम् अहम् इच्छामि यत् अत्र तु लेखितुं किमपि नास्ति, श्रवणमेव। सम्यक् श्रवणं कुर्वन्तु, पुनः वदन्तु। ये पाठं कुर्वन्ति, ये शिबिर अध्यापकाः सन्ति, अध्यापिका भवति, सः सा वा तद् वदति, भवतः नाम किं? मम नाम रमेशः। तस्य अनुसरणमेव। एवं कृत्वा 10 दिनेभ्यः एव
घण्टाद्वयात्मकं घण्टात्रयात्मकम् अथवा निरन्तरतया संस्कृते सम्भाषयितुम् अस्माभिः शक्यते। प्रायः वयं जानीमः अस्माकं स्वीयभाषा राज्यभाषा गृहभाषा यद्भवति तत्रत्य भाषायाम् उपयुज्यमानानां पदानां गणनाम् एकवारं करोतु। प्रतिदिनं यावत् वयं प्रायः 100 अथवा 50-100 पदानाम् उपयोगमेव कुर्मः आजीवनं। यदि यः कोऽपि प्रतिनित्यं भाषणादिकं दातुं गच्छति चेत् तस्य इतोप्यधिकं प्रायः 250 परिचयः भवति तावदेव, अथवा 500 पदानां आवश्यकता अथवा परिचयः भवेत्। अन्यत् सर्वम् अस्माकं जीवनं यापयितुं 100 आरभ्य 1,100 पदानां पर्यन्तमेव आवश्यकता अस्माकं भवति। तादृशी पदानां समुच्चयम् अत्र पाठ्यते। तदनन्तरं तस्य कथम् उपयोगः क्रियते, उदाहरणार्थं यद्वयं योजयामः तस्य प्रत्ययः इति वदन्ति। अत्र स्वीयराज्यभाषासु उपयुज्यमानासु संस्कृतपदेषु संस्कृतप्रत्ययः उपयुज्य वदामः। अतः अस्माकं पदस्य परिचयः पूर्वमेव भवति। तस्य संस्कृतप्रत्ययमेव योजयित्वा तत् सुलभतया कथं सम्भाषयितुं शक्यते इति अत्र प्रदर्श्यन्ते, तथैव पाठ्यते। भवद्भिः किं करणीयं, तस्य अनुसरणं, तस्य अनुकरणम् एतत् कर्तव्यम्। एतत् कुर्वन्ति चेत् 10मे दिने भवद्भिरपि एवमेव भाषणं दातुं शक्यते। किमर्थम् इत्युक्ते अहमपि एवमेव संस्कृतसम्भाषणशिबिरं प्रविश्य संस्कृतसम्भाषणम् आरब्धवान्। इतः परं पुनः आगामी वर्षे यदा एतद् अस्माकं राष्ट्रीयगोष्ठी वा विश्वसंस्कृतसम्मेलनादिकं प्रचलति तदा भवद्भिः सर्वैरपि तत्र आगत्य एवमेव भाषणं कर्तव्यमिति मम इच्छा अस्ति। सर्वेषां शुभं भवतु इत्युक्त्वा विरमामि। नमो नमः। सत्यं भणितं मान्यवैराः, वस्तुतः भवद्भिः उपदिष्टाः उपदेशाः अनुकरणीयाः स्मर्तव्याः। वयं सर्वे जानीमः पदानां संयोगत्वेन एव वयं भाषणं साधयितुं शक्नुमः। अतः पदानि आवश्यकानि भवति। पदानि सर्वदा वयं स्मरामः। वयं संस्कृतपदानाम् अन्वेषणं कुर्मः। तदर्थं सम्भाषणवर्गे भवतां सर्वेषाम् उपस्थितिः अनिवार्यतया एव प्रसिद्धातव्या एव। अतः पुनरपि अहं महाभागानां कृते हार्दिकं धन्यवादं वितनोमि। सम्प्रतिरस्ति अध्यक्षवैराणाम् उत सभापति महाभागानाम् एव आशीर्वचनम् उपदेशपरकं निर्देशम् इत्यादिकम्। अतः अहम् अद्यतनीय उद्घाटनसत्रस्य ये खलु अध्यक्षवैराः सन्ति मान्याः डॉक्टर विपिन बिहारी शतपथि महाभागानां कृते सविनयं श्रद्धापुरस्सरम् अनुरोधं करोमि यत् स्ववचनैः अस्मान् उपदर्शनं कुर्वन्तु, अस्मान् मार्गदर्शनं कुर्वन्तु इति। ओम नमो नमः। हरि ओम। सर्वेभ्यो नमो नमः। अहम् अद्य प्रायतः किञ्चित् वक्तुम् इच्छामि, यतोहि समयः अग्रे गच्छति। अद्य प्रथमदिवसः भवति। किञ्चित् अवश्यं तु पाठनीयम् अस्ति। केवलम् अहं कृतज्ञतां ज्ञापयितुम् इच्छामि अद्यतन कार्यक्रमस्य ये याः मुख्यातिथि वर्याः डॉक्टर एस सुमति महोदयाः सा तु अत्र मिलिताः असम राज्ये। पुनः तत्र अस्माकं एम वी रमेश जोइस महोदयाः बहु सम्यक् प्रस्तावं प्रदत्तवन्तः। अस्मिन् कार्यक्रमे अस्माकं लोकभाषा प्रचार समितेः
यः यः आधारपुरुषः वा ये आधारपुरुषाः भवन्ति डॉक्टर सदानंद दीक्षित महोदय तेपि सर्वं सूचितवन्तः। अहं केवलम् अत्र ये छात्राः सन्ति, ये भागभागिनः सन्ति, तेषां कृते किञ्चित् कथयामि। नाम उदाहरणरूपेण भवन्तः अत्र पश्यन्तु, अस्माकं एम.वी. रमेश जोइस महोदयाः ते पारंपरिकरूपेण संस्कृतं न अधीतवन्तः, कुत्रापि संस्कृतं न पठितवन्तः। केवलं संस्कृत संभाषणवर्गे योगदानं कृत्वा साग्रहं पठित्वा निरन्तरं संस्कृताभ्यासं कुर्वन्ति, अधुना सम्यक्तया कथयन्ति। मम कथनस्य अभिप्रायः अस्ति, ये शिबिरार्थिनः अत्र समागताः सन्ति, भवन्तः 20 दिनानि अत्र भागग्रहणं करिष्यन्ति। प्रायतः प्रथम दिवस पुनः अन्तिम दिवस तु पाठदानं प्रायतः न भवति, तर्हि 18 दिनानि, तत्र प्रतिदिनं 1 घण्टा भवति समयः। तर्हि कथं संस्कृतेन संभाषणं कर्तुं भवन्तः पारयन्ति। भवत्सु अपि बहवः सन्ति ये संस्कृतं जानन्ति, तत्र महाविद्यालये अपि संस्कृतं पठितवन्तः, अधुना अपि केचन अध्यापकाः सन्ति ये संस्कृतं जानन्ति, परन्तु तत्र संभाषणे अभ्यासः नास्ति। अस्माकम् अत्र संभाषणवर्गे वा शिबिरे अत्र व्याकरणं वयं न पाठयामः, तत्र रहस्यमपि न कथयामः। केवलम् अस्माकम् उद्देश्यम् अस्ति, भवन्तः शृण्वन्तु, कथयन्तु। देवनागरी लिपिज्ञानम् अस्ति वा नास्ति तद्विषये चिन्ता मास्तु, व्याकरणज्ञानम् अस्ति वा नास्ति तद्विषये अपि न चिन्तयन्तु, केवलं शृण्वन्तु, कथयन्तु। यथा शिशु स किं करोति, माता किं वदति, पिता किं वदति, भ्राता भगिनी कः किं वदति, शृणोति, कथयति। वा कोऽपि ज्येष्ठः जन यदि अपरं प्रदेशं प्रति गच्छति, वयस्कजन, स किं तत्र प्रथमतः लिपिज्ञानविषये चिन्तयति वा न, व्याकरणविषये चिन्तयति वा न, स किं करोति, तत्र कः किं कथयति, शृणोति, स्मरति, अनन्तरं कथयति। त्रुटि भवेत् कदाचित्, संभाषणे त्रुटि न धर्तव्या, लेखने तो धर्तव्या, संभाषणे न। कदाचित् अपि एक असमीयः अपि वदति, अरे ऑटो रिक्शा स्टेशन गमिष्यति, स्टेशन अपि वदति, ऑटो रिक्शा अपि वदति। तर्हि संभाषणे यदि आङ्ग्लपदानां व्यवहारः भवति तत्र काठिन्यं नास्ति प्रथमतः। अनन्तरं शनैः शनैः यदा संभाषणस्य अभ्यासः सम्यक्तया भविष्यति, अनन्तरं पुनः तस्य संस्कृतरूपं वयं व्यवहारं करिष्यामः। अधुना तु प्रायतः 12 निमेषाः सन्ति। अहम् अनुरोधं करोमि, यदि भगिनी सागरिका तत्र पुनः 10 निमेषं नाम 10:09 किञ्चित् पाठयिष्यति, प्रथमदिवसे छात्राः किञ्चित् उपकृताः भविष्यन्ति। सर्वेषां कृते कृतज्ञतां धन्यवादं च विज्ञाप्य विरमामि। नमो नमः। अनन्ताः धन्यवादाः मान्यवैराः, भूरिशो धन्यवादाः। अस्माकम् अद्यतनीय उद्घाटनसत्रस्य ये खलु महानुभावाः, ये खलु संस्कृतस्य पंडिताः अत्र समासीनाः जाताः, तेषां सर्वेषां कृते हार्दिकं धन्यवादं वितनोमि। पुनश्च ये खलु प्रशिक्षार्थिनः सन्ति, ते अपि कृपया यथा समयम् अत्र उपस्थिताः भवन्तु, यथा समयं यथा साध्यं पाठग्रहणं कुर्वन्तु, उच्चारयन्तु, सम्भाषणं च कुर्वन्तु इति मम अनुरोधः वर्तते। अतः इदानीं पाठग्रहणस्य अथवा पाठदानस्य अत्र समयः सञ्जातः। सम्प्रतिः भवन्तः सर्वे पश्यन्तु, शृण्वन्तु च। नमो नमः। अद्यतनीय कक्षायां भवतां सर्वेषां
हार्दं हार्दं स्वागतमस्ति। इदानीं वयं पठामः। सर्वादौ अस्माकं वर्गे सङ्कल्पमन्त्रस्य पाठः भवति। भवन्तः पश्यन्तु, अनन्तरम् अभ्यासं च कुर्वन्तु। अत्र अहं दर्शयामि। दृश्यते वा? आमाम्। अस्तु। सङ्कल्पमन्त्रः अहम् अद्य एकवारम् उच्चारयामि, भवन्तः शृण्वन्तु। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रचाराय नैजं सर्वं त्यजाम्यहम्। संस्कृते च सदा भक्तिः, वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवः, संस्कृतस्य कृते मनः। आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। नमो नमः, धन्यवादः। एवं प्रकारेण वयं कक्षायाः प्रारम्भे सङ्कल्पमन्त्रं वदामः। इतः परमस्ति अस्माकं कक्षायाः प्रारम्भः। अतः सर्वादौ अहं भवतां सर्वेषां समक्षं परिचयपैरायं साधयितुम् इच्छामि। यदा कदाचित् वयं केनापि सह परिचयं कुर्मः, तस्मिन् समये वयं कथं परिचयं कुर्मः, आदानप्रदानम् इति कथं भवति, तस्मिन् विषये वयं पश्यामः। नमो नमः। मम नाम सागरिका। मम नाम सागरिका। मम नाम सागरिका। सोमदत्त महोदय, भवतः नाम किम्? नमो नमः। मम नाम सोमदत्ता हाटी। सोमदत्ता, अस्तु, भवतु नाम। तर्हि अत्र अहं वदामि देवाशिष महोदय। सोमदत्ता इति स्त्रीलिङ्गे अस्ति, अतः देवाशिष महोदय, भवतः नाम किम्? देवाशिष महोदय, भवतः नाम किम्? मम नाम देवाशिष मण्डल। अस्तु, धन्यवादः। मम नाम सागरिका। मम नाम सागरिका। कृष्ण महोदय, भवतः नाम किम्? नमो नमः। मम नाम पलक। ओ, कृष्णा लिखितमस्ति। अस्तु, भवतु तर्हि। पुरुषः नास्ति। अमरजित महोदय, भवतः नाम किम्? मम नाम। नमो नमः। नमो नमः। मोर नाम अमरजीत ठाकुर। भवतः नाम किम्? मम नाम। मम नाम अमरजीत ठाकुर। सुन्दरं, नमो नमः। धन्यवादः। नमो नमः, धन्यवादः। पुनश्च अस्ति मम नाम सागरिका। मम नाम सागरिका। गौरीशङ्कर महोदय, भवतः नाम किम्?
गौरीशंकर महोदय भवतः नाम किम्? अस्तु, भानु महोदय भवतः नाम किम्? हरि ओम्। मम नाम आम्, भानुदास। सुन्दरं, धन्यवादः। अस्तु, तर्हि पुरुषः भवति चेत् तर्हि भवतः नाम किम् इति वक्तव्यम्। भवतः नाम किम्? अंकित महोदय भवतः नाम किम्? मम नाम अंकित मिश्रा। सुन्दरं, धन्यवादः। इदानीं वयं पश्यामः स्त्रीलिङ्गे कथं भवति। मम नाम सागरिका। मम नाम सागरिका। वर्षा महोदया भवत्याः नाम किम्? मम नाम वर्षाराणी। भवत्याः नाम किम्? मम नाम सागरिका। अस्तु, धन्यवादः। पुनश्च अत्र मम नाम सागरिका नेहा महोदया भवत्याः नाम किम्? नेहा महोदया नेहा महोदया प्रायशः तत्र नास्ति। अस्तु, भवतु। पुनश्च अत्र अस्ति रमला महोदया भवत्याः नाम किम्? रमला महोदया। अस्तु, भवतु। अत्र अस्ति पुनरपि महिलासु ज्योति महोदया। मम नाम सागरिका। भवत्याः नाम किम्? नमो नमः। मम नाम ज्योति गुप्ता। सुन्दरं, धन्यवादः। मम नाम ज्योति गुप्ता। उत्तमं, सुन्दरमस्ति। मम नाम सागरिका। आल्पना महोदया भवत्याः नाम किम्? नमो नमः महोदय, मम नाम अल्पना गुप्ता। सुन्दरं, धन्यवादः। पुनश्च सावित्री महोदया भवत्याः नाम किम्? सावित्री महोदया भवत्याः नाम किम्? स्वीटी महोदया भवत्याः नाम किम्? स्वीटी महोदया। प्रायशः तत्र समस्या वर्तते। अस्तु, भवतु नाम तर्हि। सोमदत्ता अस्ति, सोमदत्ता अस्ति। सोमदत्ता महोदया भवत्याः नाम किम्? मम नाम सोमदत्ता। भवत्याः सुन्दरं, नाम? मम नाम सागरिका। सुन्दरं, धन्यवादः। दिव्याशा महोदया भवत्याः नाम किम्? मम नाम दिव्यासा। भवत्याः नाम किम्? मम नाम सागरिका। अस्तु, धन्यवादः। तर्हि पुल्लिङ्गे नमो भवति। नमः महोदय, मम नमो नाम नमः। स्मृति साहा। सुन्दरं, धन्यवादः। तर्हि एवं प्रकारेण परिचयपैरायः भवति। यदि पुल्लिङ्गे भवति तर्हि भवतः नाम किम्? स्त्रीलिङ्गे भवति चेत् भवत्याः नाम किम्? पुल्लिङ्गे भवतः, स्त्रीलिङ्गे भवत्याः। भवन्तः वदन्तु, पुल्लिङ्गे भवतः नाम किम्? वदन्तु। भवतः नाम किम्? भवतः नाम किम्? भवतः नाम भवतः किम्? नाम किम्? धन्यवादः। स्त्रीलिङ्गे भवत्याः नाम किम्? भवत्याः नाम किम्? भवत्याः नाम भवत्याः नाम नाम किम्? किम्? सुन्दरं, धन्यवादः, धन्यवादः। अधुना तर्हि देवाशिष महोदयः पुनश्च अंकित महोदयः प्रश्नं पृच्छतु। सर्वादौ देवाशिष महोदयः वदतु, भवतः नाम किम्?
भवतः नाम किम्? अंकितमहोदय वदतु। भवतः नाम किम्? उत्तरं ददातु। प्रथमं मम नाम। मम नाम अंकित मिश्रा। आम्। मम प्रश्न नाम देवाशीष। आम्। प्रश्नः कथं भवति, यथा अहं वदामि तथा एव। हा, अमरजीत महोदय, अमरजीत महोदय, भानु महोदय। मोरा नाम अमरजीत ठाकुर। मम नाम वदतु। मम नाम। मम नाम मम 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 नाम अमरजीत ठाकुर। सुन्दरं। भवतः नाम किं? पृच्छतु। वदतु, भवतः नाम किम्? अस्तु, अमरदीप महोदय प्रायशः निष्कासितः जातः, भवतु नाम। अधुना तर्हि अत्र समीर महोदय वर्तते। समीर महोदय, समीर महोदय, भवतु नाम। गौरीशङ्कर महोदय, गौरीशङ्कर महोदय। अस्तु, प्रायशः ते अत्र न सन्ति। भवतु नाम। हा, अमरजीत महोदय पुनः वदतु, भवतः नाम किम्? आप ऐसा पूछिए। मम नाम अमरजीत ठाकुर। भवतः नाम किम्? वदतु। मम नाम अमरजीत ठाकुर। न, उत्तरं तु अभवत्, समाप्तम्। उत्तरं समाप्तम्। इदानीं प्रश्नः। अभी मैं आपको बोलने के लिए बोल रही हूँ कि प्रश्न पूछिए। आप भानु महोदय जी को पूछिए, भवतः नाम किम्? आप पूछिए, भानु महोदय जी को पूछिए, भवतः नाम किम्? हरि ओम्। अस्तु। वदतु वदतु। अस्तु, भानु महोदय कृपया पृच्छतु। अमरजीत महोदयं पृच्छतु। अमरजितः, तव नाम किम्? तव न, तव न, तव न। भवतः दुःखितं। भवतः नाम किम्? भवतः अमरजितः, भवतः नाम किम्? मोरा नाम अमरजीत ठाकुर। मम नहीं। नाम, मम नमो नाम नाम। नमो नाम मम नाम अमरजीत ठाकुर। हाँ, प्रश्न पूछिए। भवतः नाम किम? बोलिए। भवतः नाम किम? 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 भवतः नाम किम? आम, भवतः नाम किम? मम नाम भवतः नाम किम? भानुदासः। आम, जब प्रश्न पूछेंगे किसी पुरुष को तो अमरजीत महोदय आप सदा स्मरण रखिए कि भवतः नाम किम, ऐसा प्रश्न पूछना है। किसी पुरुष को पूछेंगे तो फिर ऐसा आपको पूछना होगा, ठीक है। और जब आप किसी महिला को पूछेंगे तो फिर भवत्याः नाम किम, ऐसा पूछना है, ठीक है। और अपने बारे में जब बोलेंगे, अपना नाम जब बोलना होता है तो फिर वहां पर क्या बोलना है? मम मम नाम, मम नाम इति। स्पष्टमस्ति? स्पष्टम? आम, स्पष्टम। बोलिए। आम। आम। स्पष्टम। स्पष्टम। अस्तु, धन्यवादः। तो एवं प्रकारेण किं भवति? परिचयः भवति। इदानीं बालिकासु वयं वदामः। किमपि वदति वा?
कापी अस्तु का मतलब क्या है? ठीक है, अस्तु। हो ठीक है, धन्यवाद। अस्तु। हाँ ठीक है, ऐसा ही मतलब एक अभिप्राय है। हाँ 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 ठीक है ठीक है, अस्तु अस्तु, इस तरह से हम लोग बोल सकते हैं। अस्तु भवतु नाम इदानीं बालिकासु वयं पश्यामः। यथा स्वीटी महोदया अस्ति, पुनश्च अत्र आल्पना महोदया अस्ति। प्रश्नः भवतु। स्वीटी महोदया, भवत्याः नाम किम्? मम नाम स्वीटिशः। अल्पना महोदया, भवत्याः नाम किम्? मम नाम अल्पना गुप्ता। सुन्दरं, धन्यवादः। ज्योति महोदया, पुनश्च सोमदत्ता महोदया। सोमदत्ता। सोमदत्ता मैम, ये लड़का है कि लड़की? सोमदत्ता इति, दत्ता इति अस्ति, लड़की है। सोमदत्ता महोदय, भवतः नाम किम्? नमो नमः, मम नाम सोमदत्ता। भवत्याः नाम किम्? मम नाम ज्योति गुप्ता। सुन्दरं, धन्यवादः। अस्तु, धन्यवादः। अधुना अस्ति पुनरपि वर्षाराणी महोदया, दिव्याशा महोदया, वदतु। दिव्याशा महोदया, भवत्याः नाम? मम नाम दिव्यासाः। वर्षाराणी महोदया, भवत्याः नाम किम्? मम नाम वर्षाराणी। सुन्दरं, धन्यवादः। तो एवं प्रकारेण वयम् अग्रे सरामः। ऋतु महोदया, पुनश्च अस्ति सुस्मिता महोदया, वदतु। ऋतु महोदया। भवतः नाम किं? सुस्मिता। भवत्याः वदतु। भवत्याः नाम किं? सुस्मिता। सुस्मिता महोदया, वदतु। मम नाम, वदतु। मम नाम, बोलिए सुस्मिता जी, बोलिए। मम नाम, प्रायशः समस्या वर्तते। अस्तु, भवतु नाम तर्हि। तो एवं प्रकारेण वयं ज्ञातवन्तः यत् कथं परिचयः भवति। एकवारम् अहमत्र दर्शयामि, अत्र किं भवति पश्यन्तु भवन्तः। अत्र परिचयः अस्ति, पटलं दृश्यते वा? आं महोदय, सम्यक् दृश्यते। आं महोदय। तर्हि अत्र पश्यन्तु, मम, भवतः, भवत्याः। महोदयः। आम् महोदयः। वदतु। अस्तु अर्थः किं भवति? अस्तु शब्दस्य अर्थः किं भवति? ठीक है, अस्तु। ठीक है, ठीक है इति। अस्तु, अस्तु मतलब इसका एक सामान्य संभाषण रूप का जो एक अर्थ होता है, ठीक है, अस्तु अस्तु, ठीक है, ऐसा हम लोग बोल सकते हैं। अस्तु, तर्हि अधुना पश्यन्तु, भवन्तः उच्चारणं कुर्वन्तु। आप सब उच्चारण कीजिए। मम, भवतः, भवत्याः, उच्चारण कीजिए। मम, मम, भवतः, भवत्याः। भवत्याः, भवत्याः। हाँ, मम नाम गणेशः, वदन्तु। नाम गणेशः। भवतः नाम किम्? भवतः नाम किम्? मम नाम रामकृष्णः। सुन्दरम्। अत्र महिला निमित्तमेव अत्र पृच्छति,
मम नाम गणेशः भवत्याः नाम मम मम नाम नाम मम नाम गणेश भवत्या भवतः नाम नाम किम्? किम्? मम नाम सीता मम मम नाम मम नाम सीता। सीता। सुन्दरं धन्यवादः अत्र पुल्लिङ्ग भवति चेत् भवतः नाम किम् मम नाम भवतः नाम किम्? मम नाम विवेकानन्दः मम नाम विवेकानन्दः। विवेकानन्दः। हाँ अत्र स्त्रीलिङ्गे अस्ति भवत्याः नाम किम् भवत्याः नाम किम्? उत्तरमस्ति मम नाम लता मम नाम लता। आम् तो एवं प्रकारेण श्वः अपि वयम् अभ्यासं करिष्यामः मम भवतः भवत्याः मम भवतः भवत्याः स्पष्टमस्ति स्पष्टम् आम् आम् अस्तु धन्यवाद आम मतलब हाँ आम इसका अर्थ होता है हाँ ठीक है अस्तु भवतु इदानीं समयः अपि सञ्जातः शान्तिमन्त्रेण वयं कक्षायाः समाप्तिं कुर्मः सर्वे सम्यकतया उपविशन्तु आप सभी अच्छे से बैठ जाइए पूर्वं सूचनामपि ददातु आमामां सूचना यथा कालम् आगमिष्यन्ति आमां सत्यम् तत् आमाम् अत्र मन्यः विभूतिमहाभागाः सन्ति प्रायशः अहम् अनुरोधं करोमि कृपया या सूचना वर्तते तां सूचनाम् अत्र उपस्थापयतु सर्वेभ्यः सर्वश्च नमो नमः तथा किमपि कथयितुं नास्ति परन्तु स्वारभ्य सर्वे निर्धारितसमयात् एव आगच्छन्तु 10 निमेषात् प्रागेव योगदानं करणीयम् अधिकाधिकम् आगमिष्यति चेत् सपाद 8 मध्ये प्रवेश करणीयम् ततः परं प्रवेशाय अनुमतिं लेखनी खातिकां नीत्वा एव आगच्छन्तु यत् पठनं भवति सागरिका भगिनी यत् पाठयति तदेव खातिकायां लिखतु परन्तु निर्धारित समये आगच्छन्तु यदा सागरिका भगिनी प्रश्नं करिष्यति यस्य कृते प्रश्नं भविष्यति अथवा यस्य कृते प्रश्नं करिष्यति सा एव कथयिष्यति अथवा सः कथयिष्यति येषां कृते प्रश्नं न भविष्यति तेषां माइक्रोफोन म्यूट कृत्वा स्थापयन्तु न चेत् पठने विघ्नं भविष्यति अस्तु तर्हि धन्यवादः शुभरात्रि शान्तिपाठं भवतु अस्तु अस्तु धन्यवादः मन्यः इदानीं शान्तिपाठं कुर्मः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 सर्वेभ्यो नमो नमः पुनर्मेलिष्यामः सर्वे शुभं धन्यवादाः नमो नमः